CIET NCERT द्वारा प्रस्तुतम् अस्ति। षष्ठी कक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। पृष्ठसङ्ख्या 18। एकादशः पाठः। पृथिव्यां त्रीणि रत्नानि। अस्मिन् पाठे बहूनि चित्राणि सन्ति। अत्र प्रथमे चित्रे शिक्षकस्य हस्ते कानिचन स्फोरकपत्राणि सन्ति। सः कक्षायाम् उपस्थितैः छात्रैः सह वार्तालापं करोति। छात्राः, पश्यन्तु, अद्य मम हस्ते स्फोरकपत्राणि सन्ति। श्रीमन्, स्फोरकपत्रे किमस्ति? द्वितीये चित्रे एकः शिक्षकः स्वहस्ते एकं स्फोरकपत्रं प्रकाशयति। एका छात्रा सोत्साहेन स्फोरकपत्रे चित्रं पश्यति। छात्राः, एतानि स्फोरकपत्राणि भित्तौ स्थापयन्तु, तदनन्तरं स्वयमेव पश्यन्तु। श्रीमन्, स्फोरकपत्रे तु सुन्दरं चित्रमस्ति, श्लोकाः अपि सन्ति। अग्रिमे चित्रे शिक्षकः छात्रान् अवबोधयति। छात्राश्च चिन्तयन्ति, परस्परं चर्चां च कुर्वन्ति। सत्यम्, एतानि सुभाषितानि सन्ति। सुन्दरवचनानि एव सुभाषितानि भवन्ति। एतानि अस्माकं कृते उत्तमकार्यार्थं प्रेरणां यच्छन्ति। श्रीमन्, तर्हि वयं सुभाषितानि पठामः। पृष्ठसङ्ख्या 19। पृथिव्यां त्रीणि रत्नानि, जलमन्नं सुभाषितं, मूढैः पाषाणखण्डेषु रत्नसंज्ञा विधीयते। पदच्छेदः। पृथिव्यां त्रीणि रत्नानि, जलम् अन्नं सुभाषितं, मूढैः पाषाणखण्डेषु रत्नसंज्ञा विधीयते। अन्वयः। पृथिव्यां जलम् अन्नं सुभाषितम् इति त्रीणि रत्नानि सन्ति। मूढैः पाषाणखण्डेषु रत्नसंज्ञा विधीयते। भावार्थः। पृथिव्यां त्रीणि रत्नानि सन्ति। तानि रत्नानि जलम् अन्नं सुभाषितं च भवन्ति, किन्तु मूर्खजनाः तु पाषाणखण्डान् रत्नानि इति वदन्ति। अयमेव भावः चित्रमाध्यमेन वर्णितः। द्वौ बालकौ वृक्षस्य अधः स्तः। एकः बालकः भोजनं खादति, अपरश्च लेखन्या पुस्तिकायां लिखति। अयं निजः परो वेत्ति, गणनालघुचेतसाम्, उदारचरितानां तु वसुधैव कुटुम्बकम्। अत्र एकं चित्रमस्ति। चित्रे एकः महात्मा वर्तते। सः ध्यानमग्नः अस्ति। तस्य कण्ठे रुद्राक्षमाला अस्ति। हस्तयोः च पृथिवीं दृष्टान्तरूपेण धारयति। अयं निजः परो वेत्ति, गणनालघुचेतसाम्, उदारचरितानां तु वसुधैव कुटुम्बकम्। पदच्छेदः। अयं निजः परः वा इति गणना लघुचेतसाम्, उदारचरितानां तु वसुधा एव कुटुम्बकम्। अन्वयः। अयं निजः परः वा इति गणना लघुचेतसां जनानां भवति। उदारचरितानां जनानां तु वसुधा एव कुटुम्बकं भवति। भावार्थः। एषः स्वजनः अस्ति, एषः च परः जनः अस्ति इति एतादृशं चिन्तनं तु सङ्कुचितभावयुक्तानां जनानां भवति। येषाम् उदारस्वभावः अस्ति, तेषां कृते तु सम्पूर्णा पृथिवी एव परिवारः भवति। पृष्ठसङ्ख्या 20। अत्र एकं चित्रमस्ति। चित्रे बहवः कृषकाः सन्ति। एकः सस्यानि रोपयति, अपरः च कृषकः बलिवर्दौ ताडयति। उद्यमेन हि सिद्ध्यन्ति कार्याणि न मनोरथैः, न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः। पदच्छेदः। उद्यमेन हि सिद्ध्यन्ति कार्याणि न मनोरथैः, न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः। अन्वयः। कार्याणि उद्यमेन हि सिद्ध्यन्ति, मनोरथैः न सिद्ध्यन्ति। यथा
मृगाः स्वयं सुप्तस्य सिंहस्य मुखे न प्रविशन्ति। अपरे चित्रे एकः सिंहः सुप्तः अस्ति, तस्य उपरि एकः मृगः कूर्दति। भावार्थः: वयं यानि कार्याणि कुर्मः तानि केवलम् इच्छया न सिद्ध्यन्ति, कार्यस्य सिद्ध्यर्थं परिश्रमः तु आवश्यकः एव। सिंहः यद्यपि शक्तिमान् भवति, तथापि आहारस्य कृते सः अपि परिश्रमं करोति। सुप्तस्य सिंहस्य मुखे मृगाः स्वयम् एव न प्रविशन्ति। अपरे चित्रे एकः वृद्धः अस्ति, एकः बालकः च अस्ति। बालकः वृद्धं प्रणमति। वृद्धः हस्तं प्रसार्य 4 वस्तूनि दर्शयति। अभिवादनशीलस्य नित्यं वृद्धोपसेविनः 4 तस्य वर्धन्ते आयुर्विद्या यशो बलम्। पदच्छेदः: अभिवादनशीलस्य नित्यं वृद्धोपसेविनः 4 तस्य वर्धन्ते आयु विद्या यशः बलम्। अन्वयः: तस्य नित्यम् अभिवादनशीलस्य वृद्धोपसेविनः आयुः विद्या यशः बलं च इति 4 वर्धन्ते। भावार्थः: यः जनः सर्वदा वृद्धानां ज्येष्ठानां च सेवां सम्मानं च करोति, तथा च यः तान् सविनयं प्रणमति, तस्य जनस्य आयुः विद्या यशः बलं च वर्धन्ते। पृष्ठसङ्ख्या 21. अत्र एकं चित्रमस्ति। चित्रे केचन जनाः पर्वतारोहणं कुर्वन्ति। ते स्वपृष्ठभागे स्यूतकानि धारयित्वा आरोहणं कुर्वन्ति। उद्यमः, साहसं, धैर्यं, बुद्धिः, शक्तिः, पराक्रमः षडेते यत्र वर्तन्ते तत्र देवः सहायकृत्। पदच्छेदः: उद्यमः, साहसं, धैर्यं, बुद्धिः, शक्तिः, पराक्रमः षड् एते यत्र वर्तन्ते तत्र देवः सहायकृत्। अन्वयः: यत्र उद्यमः, साहसं, धैर्यं, बुद्धिः, शक्तिः, पराक्रमः च एते षड् वर्तन्ते तत्र देवः सहायकृत् भवति। भावार्थः: यः जनः परिश्रमं करोति, साहसं करोति, धैर्यं धरति, बुद्धेः प्रयोगं करोति, बलशाली वर्तते, पराक्रमी च वर्तते, तस्य कार्ये परमेश्वरः अपि सहायतां करोति। अपरे चित्रे एकः शिक्षकः छात्रान् पुस्तकं ददाति। विद्या ददाति विनयं, विनयाद्याति पात्रतां, पात्रत्वात् धनमाप्नोति, धनात् धर्मं, ततः सुखम्। पदच्छेदः: विद्या ददाति विनयं, विनयात् याति पात्रतां, पात्रत्वात् धनम् आप्नोति, धनात् धर्मं, ततः सुखम्। अन्वयः: विद्या विनयं ददाति। मनुष्यः विनयात् पात्रतां याति, पात्रत्वात् धनम् आप्नोति, धनात् धर्मं, ततः सुखं च आप्नोति। भावार्थः: विद्या विनयं ददाति। विनयकारणेन जनः योग्यतां प्राप्नोति। योग्यः जनः सरलतया धनम् अर्जयति। धनेन धर्मम् आचरति। धर्मस्य आचरणेन जनः सुखं प्राप्नोति। अतः विद्या अवश्यमेव सुखं ददाति। पृष्ठसङ्ख्या 22. अत्र एकं भारतमातुः चित्रमस्ति। भारतमातुः वामहस्ते त्रिवर्णः ध्वजः वर्तते। दक्षिणहस्ते आशीर्वादमुद्रा अस्ति। पृष्ठभागे सिंहः अस्ति। भारतस्य मानचित्रं च पृष्ठभागे अस्ति। अपि स्वर्णमयी लङ्का न मे लक्ष्मण रोचते, जननी जन्मभूमिश्च स्वर्गादपि गरीयसी। पदच्छेदः: अपि स्वर्णमयी लङ्का न मे लक्ष्मण रोचते, जननी जन्मभूमिः च स्वर्गात् अपि गरीयसी। अन्वयः: हे लक्ष्मण, स्वर्णमयी अपि लङ्का मे मह्यं न रोचते।
यतो हि जननी जन्मभूमि च स्वर्गात् अपि गरीयसी भवति। भावार्थः। श्रीरामः लक्ष्मणं कथयति यत् हे लक्ष्मण, यद्यपि लङ्का स्वर्णमयी अस्ति तथापि लङ्कायां निवासः न मह्यं रोचते, यतः जननी जन्मभूमिः च इति द्वयं स्वर्गात् अपि श्रेष्ठम् अस्ति, अतः मातृभूमौ निवासः उचितः। अपरे चित्रे पुस्तकानि सन्ति। पुस्तकस्था तु या विद्या परहस्तगतं धनं कार्यकाले समुत्पन्ने न सा विद्या न तद्धनम्। पदच्छेदः। पुस्तकस्था तु या विद्या परहस्तगतं धनं कार्यकाले समुत्पन्ने न सा विद्या न तद्धनम्। अन्वयः। पुस्तकस्था तु या विद्या अस्ति परहस्तगतं च यद् धनम् अस्ति तद् उभयमपि कार्यकाले समुत्पन्ने सति न सा विद्या न च तद् धनं स्वस्य उपयोगाय भवति। भावार्थः। कस्यचित् समीपे अनेकानि पुस्तकानि सन्ति, किन्तु यदि तानि न कदापि पठितानि तर्हि पुस्तके लिखितं ज्ञानं समागते अवसरे सहायकं न भवति, अपितु बुद्धिस्था विद्या एव कार्यं साधयति। एवमेव अन्येभ्यः प्रदत्तं धनमपि समागते अवसरे सहायकं न भवति। स्वहस्ते यद् धनं भवति तदेव धनं कार्यं साधयति इति। अयं भावः चित्रमाध्यमेन वर्णितः। चित्रे द्वौ जनौ स्तः। एकस्य जनस्य हस्ते रूप्यकाणि सन्ति। स अपरं जनं स्वरूप्यकाणि ददाति। पृष्ठसङ्ख्या 23। वयं शब्दार्थान् जानीमः। तालिका। शब्दः, अर्थः, हिंदी, इंग्लिश, मातृभाषया अर्थं लिखन्तु। मूढ़ः, मूर्खजनः, मूर्खों के द्वारा। बाय फूल्स, रिक्तस्थानम्। निजः, स्वकीयः, अपना, ओन, रिक्तस्थानम्। परः, अन्यः जनः, अन्य, अदर, रिक्तस्थानम्। लघुचेतसां, संकुचित हृदयानां, क्षुद्र हृदय वालों का। ऑफ नैरो माइंडेड, रिक्तस्थानम्। वसुधा, धरित्री, पृथ्वी, अर्थ, रिक्तस्थानम्। उद्यमेन, परिश्रमेण, परिश्रम से, एफर्ट, रिक्तस्थानम्। वृद्धोपसेविनः, वृद्धानां सेवकस्य, बुजुर्गों की सेवा करने वाले का। ऑफ द पर्सन हु सर्व्स एल्डर्स, रिक्तस्थानम्। सहायकृत, सहायकः, सहायता करने वाला। ऑन हु हेल्प्स, रिपीट, वन हु हेल्प्स, रिक्तस्थानम्। पात्रताम, योग्यताम, योग्यता को। एबिलिटी, रिक्तस्थानम्। आपनोति, प्राप्तं करोति, प्राप्त करता है। रिसीव्स, रिक्तस्थानम्। गरीयसी, ज्येष्ठा, बड़ी, ग्रेट, रिक्तस्थानम्। परहस्तेषु, अन्येषां हस्तेषु, अन्यों के हाथ में। इन अदर्स हैंड, रिक्तस्थानम्। रिक्तस्थानानि आत्मना पूरणीयानि। वयम् अभ्यासं कुर्मः। प्रश्न संख्या 1। एतानि सर्वाणि सुभाषितानि उच्चैः पठन्तु, स्मरन्तु, लिखन्तु च। प्रश्न संख्या 2। अधोलिखितानां प्रश्नानाम् उत्तराणि एकपदेन लिखन्तु। क. पृथिव्यां कति रत्नानि सन्ति? ख. अयं निजः परो वा इति गणना केषां भवति? ग. कार्याणि केन सिद्ध्यन्ति? घ. विद्या किं ददाति? ङ. जननी जन्मभूमिश्च कस्मात् गरीयसी? च. लंका कीदृशी आसीत्? पृष्ठ संख्या 24। प्रश्न संख्या 3। अधोलिखितानां प्रश्नानाम् एकवाक्येन उत्तराणि लिखन्तु। क. पृथिव्यां त्रीणि रत्नानि कानि सन्ति? ख. उदारचरितानां भावः कः भवति? ग.
मृगाः स्वयमेव कस्य मुखे न प्रविशन्ति। घ अभिवादनशीलस्य नित्यं कानि वर्धन्ते। ङ मनुष्यः धनात् किम् आप्नोति। च उत्पन्नेषु कार्येषु कीदृशं धनम् उपयोगाय न भवति। प्रश्न संख्या 4 चित्रं दृष्ट्वा वाक्यानि रचयन्तु। अत्र कानिचन चित्राणि सन्ति। सेवफलस्य चित्रं, काष्ठस्य चित्रं, बृहद्वृक्षस्य चित्रं, पाटलपुष्पस्य चित्रं, पत्रस्य चित्रम्, एकः लघुवृक्षः, तस्य पृष्ठभागे सूर्यः आतपं प्रसारयति, वृक्षस्य अधोभागे छाया अस्ति। कर्गदानां चित्रम्। उदाहरणं वृक्षः फलानि यच्छति। त्वं फलानि स्वीकरोषि। अहं फलानि स्वीकरोमि। क रिक्तस्थानं, ख रिक्तस्थानं, ग रिक्तस्थानं, घ रिक्तस्थानं, ङ रिक्तस्थानं। रिपीट रिक्तस्थानानि आत्मना पूरणीयानि। पृष्ठसंख्या 25 प्रश्न संख्या 5 अधोलिखितानि वाक्यानि पठित्वा आम् अथवा न इति लिखन्तु। यथा किं पृथिव्यां त्रीणि रत्नानि सन्ति। उत्तरम् आम्। क त्रीणि रत्नानि जलम् अन्नं पाषाणः च सन्ति। ख किं धर्मेण सुखं प्राप्यते। ग किं विद्या विनयं ददाति। घ किम् अभिवादनशीलस्य विद्या वर्धते। ङ किम् उद्यमेन कार्याणि नश्यन्ति। च किं जन्मभूमिः स्वर्गात् गरीयसी भवति। उदाहरणानुसारं प्रश्नानाम् उत्तराणि आत्मना लेखनीयानि। प्रश्न संख्या 6 चित्रे दर्शितस्य नाम लिंगं च निर्दिशन्तु। यथा पाटलपुष्पं, पुष्पं, नपुंसकलिंगं, सिंहः, रिक्तस्थानं, रिक्तस्थानं, सेवफलं, रिक्तस्थानं, रिक्तस्थानं, महिला, रिक्तस्थानं, रिक्तस्थानं, वृक्षछाया, रिक्तस्थानं, रिक्तस्थानं, पुस्तकानि, रिक्तस्थानं, रिक्तस्थानं। पृष्ठ संख्या 26 प्रश्न संख्या 7 वलये पदानि विलिख्य सुभाषितं पूरयन्तु। अत्र वलयानां चित्रमस्ति। प्रथमे वलये लिखितमस्ति विद्या, द्वितीये ददाति, रिक्तस्थानं, विनयात्, रिक्तस्थानं, धनात्, रिक्तस्थानं, धनं, रिक्तस्थानं, पात्रतां, रिक्तस्थानं, ततः रिक्तस्थानं। वलयेषु आगतानि रिक्तस्थानानि आत्मना पूरणीयानि। प्रश्न संख्या 8 पट्टिकातः पदानि चित्वा निर्देशानुसारं पदानि लिखन्तु। पट्टिका जननी, धैर्यं, विद्या, विनयः, निजः, पत्रं, बुद्धिः, मूलं, पराक्रमः, शक्तिः, धनम्, उद्यमः। क प्रथमान्त पुल्लिंग पदानि सन्ति। उदाहरणं 1 उद्यमः, 2 रिक्तस्थानं, 3 रिक्तस्थानं, 4 रिक्तस्थानं। ख प्रथमान्त स्त्रीलिंग पदानि सन्ति। 1 उदाहरणं वसुधा, 2 रिक्तस्थानं, 3 रिक्तस्थानं, 4 रिक्तस्थानं। ग प्रथमान्त नपुंसकलिंग पदानि सन्ति। 1 उदाहरणं साहसं, 2 रिक्तस्थानं, 3 रिक्तस्थानं, 4 रिक्तस्थानं। पाठगतानि सुभाषितानि स्मृत्वा रिपीट सुभाषितानि स्मृत्वा रिक्तस्थानानि पूरयन्तु। क पृथिव्यां त्रीणि रत्नानि, रिक्तस्थानं, सुभाषितं। ख
उदारचरितानां तु रिक्तस्थानं कुटुम्बकं भवति। ग उद्यमेन हि रिक्तस्थानं सिद्ध्यन्ति। घ अभिवादनशीलस्य वृद्धोपसेविनः रिक्तस्थानं वर्धन्ते। पृष्ठसङ्ख्या 27 ङ उद्यमः रिक्तस्थानं पराक्रमः। च विद्या रिक्तस्थानं ददाति। छ जननी जन्मभूमिश्च रिक्तस्थानं गरीयसी भवति। रिक्तस्थानानि आत्मना पूरणीयानि। प्रश्नसङ्ख्या 10 चित्राणि दृष्ट्वा उचितान् श्लोकांशान् लिखतु। प्रथमे चित्रे एकः जनः। प्रश्नसङ्ख्या 10 प्रश्नसङ्ख्या 10 चित्राणि दृष्ट्वा उचितान् श्लोकांशान् लिखन्तु। प्रथमे चित्रे एकः जनः अस्ति। तस्य हस्ते विदारकः अथवा हेमर इति अस्ति। सः विदारकेन पाषाणखण्डं त्रोटयति। अपरे चित्रे एकः नलकूपः अस्ति। तस्मात् जलस्य धारा प्रवाहयति। उत्पीठिकायाम् एकं पुस्तकम् अस्ति। नलकूपस्य समीपे भोजनवस्तूनि च सन्ति। अपरे चित्रे एकः जनः अपरं जनं पोटली इति ददाति। अपरं चित्रं पृथिव्याः दृष्टान्तचित्रमस्ति। केन्द्रभागे च एकं चित्रमस्ति। तच्चित्रं भारतस्य मानचित्रमस्ति। पृष्ठसङ्ख्या 28 योग्यताविस्तरः। एतानि सुभाषितानि विविधग्रन्थेभ्यः स्वीकृतानि सन्ति। तेषां ग्रन्थानां परिचयः अत्र वर्णितः अस्ति। यथा क चाणक्यनीतिः। एषः एकः नीतिग्रन्थः अस्ति। अस्य रचनाकारः चाणक्यः अस्ति। अस्मिन् ग्रन्थे सूत्ररूपेण धर्म, संस्कृति, न्यायव्यवस्था, शान्ति, सुशिक्षा इत्यादीनां विषये सुन्दरं विवरणम् अस्ति। ख मनुस्मृतिः। मनुस्मृतिः एकः प्रसिद्धः नीतिग्रन्थः, धर्मग्रन्थः च अस्ति। अस्य रचनाकारः महर्षिः मनुः अस्ति। अस्मिन् ग्रन्थे 12 अध्यायाः सन्ति। अस्मिन् ग्रन्थे संसारस्य उत्पत्तिः, धर्मः, संस्कृतिः, मनुष्यस्य कर्तव्यानि इत्यादीनां वर्णनम् अस्ति। ग पञ्चतन्त्रम्। पञ्चतन्त्रं कथाग्रन्थः अस्ति। अस्य रचनाकारः पण्डितः विष्णुशर्मा अस्ति। अस्मिन् पञ्चतन्त्राणि सन्ति। मित्रभेदः, मित्रलाभः, काकोलूकीयं, लब्धप्रणाशः, अपरीक्षितकारकं च। घ हितोपदेशः। हितोपदेशस्य रचनाकारः नारायणपण्डितः अस्ति। अस्मिन् पशुपक्षिणां कथाभिः बालानां कृते नीतिबोधः प्रस्तुतः अस्ति। ङ रामायणम्। एषः ग्रन्थः भारतीयसंस्कृतेः आदर्शस्वरूपं दर्शयति। रामायणस्य रचयिता महर्षिः वाल्मीकिः अस्ति। अस्मिन् ग्रन्थे भगवतः श्रीरामस्य चरितं वर्णितम् अस्ति। एषः ग्रन्थः आदिकाव्यम् इति नाम्ना प्रसिद्धः अस्ति। च सुभाषितरत्नभाण्डागारः। अस्मिन् ग्रन्थे सुभाषितानां सङ्ग्रहः अस्ति। विविधसंस्कृतग्रन्थेभ्यः सुभाषितानि चित्वा अस्मिन् ग्रन्थे तेषां सङ्कलनं कृतमस्ति। परियोजनाकार्यं। संख्या 1 पाठस्य सर्वाणि सुभाषितानि बृहत्स्फोरकपत्रे सचित्रं लिखित्वा कक्षायाः भित्तौ स्थापयन्तु। संख्या 2 सुभाषितेषु प्रयुक्तानां क्रियापदानां सूचीं कुर्वन्तु। तेषाम् आधारेण वाक्यरचनां कुर्वन्तु। संख्या 3 विद्या, उद्यमः, अभिवादनशीलः इत्यादि गुणाः येषु सन्ति तादृशानां पञ्चानां महापुरुषाणां जीवनपरिचयं पठन्तु लिखन्तु च। संख्या 4 वसुधैव कुटुम्बकम्
इति विषये एकां भाषणप्रतियोगिताम् आयोजयन्तु। 11 पाठः समाप्तः। शृण्वन्तः आसन् षष्ठीकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। वाचनस्वरः डॉक्टर चंचल कुमारी, ध्वन्याङ्कनं मञ्जुकुमारी, निर्माणसहयोगः कुसुमलता, निर्देशनम् एवं निर्माणं विमलेश चौधरी एवञ्च प्रस्तुतिः CIET NCERT नवदेहली भारतम्।